ॐ शिवषडक्षरी स्तोत्रम्। ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं तस्मात् ओंकाराय नमो नमः। नमन्ति मुनयः सर्वे नमन्त्यप्सरसां गणाः। नराणामादिदेवाय नकाराय नमो नमः। महातत्त्वं महादेवप्रियं ज्ञानप्रदं परं महापापहरं वन्दे मकाराय नमो नमः। शिवं शान्तं शिवाकारं शिवानुग्रहकारणं महापापहरं वन्दे शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकिः कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। यकारे संस्थितो देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति ह्यपमृत्युभयं कुतः। ॐ शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा भज मनः शिवमेव निरन्तरम्। इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीमच्छङ्करभगवत्पादपूज्यकृत शिवषडक्षरी स्तोत्रं सम्पूर्णम्।